गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। व्यक्तमिदं न किञ्चिदभवत् प्राक् प्रश्यये मायायां गुणसाम्यरुत्तविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदा मृदं च समभून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमहिष्यता किल भरा नन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वञ्च कार्यं विभो चिल्लीला हृदिमेयुषी त्वयि ददा निर्लीनता माययुः देशां नैव वदन्त्य सत्त्वमयि भोः सत्यात्मनादिष्टदां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च विभार्तकालविगता वीशांसि तृक्षात्मिकां विप्राणे त्वयि सुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुः तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साशीति गीधो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादि प्रतिबोधिदात भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहिमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महाकल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्रिवितता आसाद्य वैकारिको भूयस्तैजसदामसाविति भवन् नात्येन सर्वात्मना देवानिन्द्रियमाणिनो कृददिशा वादार्कभास्यस्विनो भग्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरका भूमन्मानसबुद्ध्यहङ्कृतिमिलच् सित्ताख्यवृत्त्यन्वितं तच्चान्दःकरणं विभो तव बलात् सत्त्वां च एवासृजत् जातस्तैजसदो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शप्तो जनित्वत्फलात् शब्दात् तदससर्जितविभो स्पर्शं तदो मारुतं तस्मात् रूपमतो महोदचरसं तोयं च कन्तं मही एवं माधवपूर्वकलनात् आत्यात्यधर्मान्वितं भूतग्राममिवं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्तदेन्द्रियगणाः देवाश्च जाताः पृथक् नोषे गुर्भुवनाण्डनिर्मितिविभो विधौ देवैरमीपिस्तथा त्वं नानाविधसुक्तिभिः नुदगुणः तत्त्वान्यमून्या विषम्
సేష్టాసక్తిముదీర్య దాని కడయన్ హైరణ్యమండంబతాః అండం తక్కలు పూర్వసృష్టసలిలే దిష్టసహస్రం సమాః నిర్బిందన్న కృధాః చతుర్దశ జగత్ రూపం విరాడాక్వయం సాహస్రైః కరపాతమూతనివహైర్ నిశ్శేష జీవాత్మకో నిర్బాధోऽसि మరుత్పురాదిభసమాం త్రాయస్వ సర్వామయా. గోపికా జీవనస్మరణం గోవింద గోవింద. శ్రీహరయే నమః.